व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। अन्यः साम्प्रतं तृतीयाध्यायस्य द्वितीयपादस्य अत्र निष्ठा इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने अयं विचारः समागतः यत् यदा तत्तवतु इत्यनयोः प्रत्यययोः यदा विधानं स्यात् तदा अनयोः निष्ठा संज्ञा स्यात्। यदा च निष्ठा संज्ञा स्यात् तदा निष्ठा इति सूत्रेण उभयोः विधानं स्यात्। अतः एवं रीत्या अत्र अन्योन्याश्रय दोषः आपतति। निष्ठायाम् इतरेतराश्रयत्वात् अप्रसिद्धिः। अतः अत्र इतरेतराश्रयस्य सत्त्वात् अत्र अप्रसिद्धिः स्यात् अनयोः इति शंका तत्र आगता। निष्ठायाम् इतरेतराश्रयत्वात् अप्रसिद्धिः स्यात्। यत् तत्र इतरेतराश्रयता कथं भवति तदा उक्तमस्ति विद्यमानयोः तवतु इत्यनयोः प्रत्ययोः तत्र संज्ञा भवति। संज्ञया च निष्ठा संज्ञा इति भवति। निष्ठा संज्ञया च तवतु एतौ प्रत्ययौ विधीयते। एवं इतरेतराश्रयस्य सत्त्वात् अत्र अनयोः विधानं न कथमपि सम्भवति इति अयं दोषः उपस्थापितः अन्योन्याश्रयरूपः। तस्य समाधानं भिन्नतया ब्रूते। द्विर्वाक्तवतु ग्रहणम् अर्थात् वारद्वयमक्तत्वतु इत्यनयोः ग्रहणं कर्तव्यं भवति। द्विर्वाक्तत्वतु ग्रहणं कर्तव्यं भवति। तत्तवतु भूते अर्थात् भूते अक्तत्वतु इत्यनयोः प्रत्ययोः विधानं भवति। तत्तवतु निष्ठा तत्तवतु अनयोः निष्ठा संज्ञा भवति। तो यदा भूते विधानं भवति तदा अनयोः निष्ठा संज्ञा भवति। अतः अन्योन्याश्रय दोषस्य आपत्तिर्न भवति। किन्तु अत्र यदि पुनः इहैव निष्ठा संज्ञापि उच्येत तवतु भूते इति ततो निष्ठा तदा तवतु निष्ठा संज्ञो भवतः इति यत् अत्र उच्यते तर्हि गौरवं भवति। किं कृतं गौरवं भवति? दिक्ततो ग्रहणं न कर्तव्यं भवति। यदा एवं उच्यते गौरववारणाय पूर्वोक्तवतु भूते इति भवतु अनन्तरं निष्ठा इति सूत्रं भवतु। अर्थात् अक्तवतु इत्यनयोः भूतकाले विधानं भवति। अनयोः निष्ठा संज्ञा भवति। अतः वारद्वयक्तवतु ग्रहणस्य आवश्यकता न भवति यदा इत्थम् उच्यते। एवमपि तौ इति वक्तव्यं स्यात्। अथवा अनयोः यथा तत्र लिटः शत्रुशानचः प्रथमा समानाधिकरणे इत्यत्र विहितयोः शत्रुशानचोः तौ सत् इति सूत्रेण तत्र सत् इति संज्ञा भवति। तथैव अत्रापि स्यात्। यतोहि तत्रापि तथा उक्तं वर्तते एवमपि तौ इति वक्तव्यं स्यात्। अर्थात् तौ निष्ठा इति एवं करणीयं स्यात्। उच्यते तौ सत् इति वचनम् असंसर्गार्थम्। यत् तौ सत् इति सूत्रे यत् तौ इति ग्रहणं कृतं वर्तते तर्हि तद्वचनं यत् सद्वचनं यद् वर्तते तर्हि असंसर्गार्थम्। यत्र संसर्गस्य स्थितिर्नास्ति तदर्थं तत्र विद्यते। यतोहि असंसक्तयोः भूतकालेन उक्तवतोः निष्ठा संज्ञा यथा स्यात्। असंसक्तयोः तत् संसक्तत्वं न भवेत्।
यतो हि अन्यथा किं स्यात् तत्रक्ता इति प्रत्ययस्य तवतु प्रत्ययस्य सहैव विधानं स्यात् अतएव असंसक्तो इत्युच्यते। तौ इत्युक्ते हि अगृहीत विशेष रूपम अपरत्र परामर्शात् न दोषः इति एतस्य कथनं वर्तते। तेन किं भवति इमिदा इति धातोः मिन्नः इति रूपं जायते तप्रत्यय कृते सदैव क्षिदा इति धातोः तत्र क्षिद इत्यनेन तत्र तप्रत्यय कृते क्षीणः इति रूपं जायते। अत्र भिन्नः क्षीणः इत्यत्र असंक्तयो भूतकालेन ततो निष्ठा संज्ञा स्यात् एवं उक्तमस्ति मिन्नः इत्यादौ ईतः क्तः इति वर्तमाने क्तः प्रत्ययः इति कथनस्य आशयः अत्र वर्तते। अग्रे तत्र विचारः भवति अन्योन्याश्रय द्विकरण दूषण परिहार विषये। यदि पुनः अदृष्ट श्रुतौ एव वक्तवतु गृहीत्वा निष्ठा संज्ञा उच्येत अर्थात अदृष्ट श्रुतौ एव वक्तवतु गृहीत्वा श्रवणं दृष्टं नास्ति एवं भूतयोः एवं भूतौ उक्तवतु इति प्रत्ययौ गृहीत्वा निष्ठा संज्ञा उच्येत तर्हि किं स्यात् एतस्य विषये कैयटः तत्र व्याख्याति इति प्रश्नस्य विषये यौ लौकिकौ प्रयोगे न दृष्टौ नापि हि शास्त्रे श्रुतौ तौक्तवतु निर्देश संज्ञा विधीयते। अर्थात लौकिके प्रयोगेपि तप्रत्ययस्य तवतु प्रत्ययस्य प्रयोगः तत्र दृष्टः नास्ति एवं तत्र यह शास्त्रेपि श्रुतौ नाम वेदेपि तथा नास्ति तौक्तवतु निर्देशत्र संज्ञा विधीयते निष्ठा इति संज्ञा तत्र एवं तस्य कथनस्य स्वरूपम् आयाति एतस्मिन्नेव प्रकरणे तत्तवतु निष्ठा इति सूत्रं कर्तव्यम्। यौ भूतेक्तवतु तौ निष्ठा संज्ञो भवतः तत्तवतु निष्ठा ताप्रत्ययस्य तवतु प्रत्ययस्य निष्ठा संज्ञा भवति। भूतकाले ययोः तत्तवतु इति इत्यनयोः प्रत्ययोः विधानं भवति तयोः निष्ठा संज्ञा भवति। तत्र संज्ञा विधानानर्थानुपत्त्या तयोः भूते विधानम् अनुमास्यते। संज्ञा विधानस्य अन्यथानुपत्तिर्न स्यात् इति कृत्वा तयोः तवतु इत्यनयोः प्रत्ययोः भूते विधानम् अनुशास्यते। एवं इतरेतरस्य दोषस्य भविष्यति इत्थं तस्य समाधानं दत्तम्। भाष्यकारेण यस्य प्रकाशनं कैयटेन सम्यक् विहितम् किन्तु तस्मिन् विषये भाष्यकारः कथयति यत् एतत् परिहारः यः परिहारः अत्र भवता प्रदत्तः स शोभना नास्ति नैव शक्यम्। दृष्टश्रुतयोर्हि न स्यात् दृष्टश्रुतयोर्हि न स्यात् दृष्टश्रुतयोः तत्र न भविति। यथा इमिदा तत्र भिन्ना इक्षिदा इति क्षीणः तस्मात् नैव शक्यम्। तथा एतत् यद्यपि तवतुः अन्यः नास्ति तथापि संज्ञा विधाने द्वयोः सह निर्देशात् अत्रापि द्विवचनेन निर्देशः वर्तते न तु द्वित्वं तत्र विवक्षितं वर्तते। अतएव दृश्यत्वो न स्यात् इत्यस्य तात्पर्यम् इति वर्तते। तेन भिन्नः इति पृथक् रूपं भवति क्षीणः इति पृथक् रूपं भवति तस्मात् नैवं शक्यम्। अर्थात् एवं तत्र तथा शक्यं नास्ति। न चेत् एवं द्विक्तवतु ग्रहणं कर्तव्यं भवति। अन्यथा अत्र किं स्यात् द्विक्तवतु ग्रहणम् अत्र कर्तव्यं स्यात्। इतरेतराश्रयं वा भवति अत्र अनुनाश्रय दोषस्यापि आपत्ति कथञ्चित् तत्र वक्तुं शक्यते। अतः यः दोषः अत्र प्रदत्तः तस्य निवारणाय
अत्र भिन्नतया व्याख्यानं भाष्यकारः विदधाति। नैष दोषः इतरेतराश्रयमात्रम् एतद्भवति, सर्वाणि च इतरेतराश्रयाणि एकत्वेन परिहृतानि सिद्धं तु नित्यशब्दत्वात्। अत्र यः दोषः अत्र इतरेतराश्रयस्य अत्र भवता प्रदत्तः वर्तते स तथा न भवितुमर्हति, यतो हि इतरेतराश्रयमात्रम् एतद्भवति। यानि यानि अत्र इतरेतराश्रयाणि सन्ति सर्वेषां तत्र एकमेव समाधानं भवति। सर्वाणि च इतरेतराश्रयाणि एकत्वेनैव उपायेन परिहृतानि भवन्ति। कश्चित् सः उपायः उच्यते सिद्धं तु नित्यशब्दत्वात्। सर्वे शब्दाः सिद्धाः, यदा सर्वे शब्दाः सिद्धाः नित्याः वर्तन्ते तर्हि नित्ययोः तत्तवतु इत्यनयोः प्रत्यययोः अत्र पूर्वं निष्ठासंज्ञा भवति। तत्तवतु निष्ठा इति सूत्रेण अनन्तरं निष्ठा इति सूत्रेण तयोः विधानं भवति। तदा उच्यते अन्यत्र यः इतरेतराश्रय दोषः वर्तते सः अन्यः, अयम् इतरेतराश्रय दोषः यः वर्तते सः अन्यः। अतः तेन सामान्येन समाधानेन एतस्य समाधानं तथा न भवितुमर्हति। नेदं तुल्यम् अन्यैः इतरेतराश्रयैः। कथमिति चेत् तत्र हि संज्ञा नित्या, अत्र तु संज्ञा अनित्या वर्तते। यथा वृद्धिरादैच्, आदैच् आत् इत्यस्य ऐच् इत्यस्य च वृद्धिसंज्ञा भवति। अत्र सामान्येन तत्र वृद्ध्यादिकाः संज्ञाः विषयनियतत्वात् नित्याः अकारादयो प्रयोगे विद्यन्ते। तत्र मृजेर्वृद्धि इत्यादिना साधुत्वमात्रम् अन्याख्यायते। मृजेर्वृद्धिः साधुर्भवति। तत्तवतु इति विषये तथा नास्ति। तत्र त इति रूपेण तवतु इति रूपेण अनयोः प्रत्यययोः कुत्रापि प्रयोगे प्रसिद्धिर्नास्ति। कथमिति चेत् अनयोः सानुबन्धकत्वात् तत्र त इति उपतिष्ठते, तवत् इति उपतिष्ठते, न च त इति तवत् इति। अतः सानुबन्धको प्रयोगे न विद्यते। अतः नित्यत्वाभावं संज्ञिनोः अभिप्रेत्य एतत्समाधानम् अत्र उक्तं भगवता भाष्यकारेण इति समाहितवान् कैयटः। अत्र विषयनियतत्वात् इति प्रतीकमादाय अत्र नागेशभट्टः किञ्चित् ब्रूते। सः कथयति संज्ञा विषयस्य शास्त्रे प्रयोगे चैकरूपत्वेन संज्ञिनः नित्यत्वात् संज्ञा नित्या। अर्थात संज्ञा विषयस्य शास्त्रे प्रयोगे च एकरूपत्वेन, यथा संज्ञा प्रयोग संज्ञा विधान समये यादृशं स्वरूपं तस्य संज्ञिनः वर्तते तदेव स्वरूपं प्रयोगेऽपि स्यात्। अत्र तथा नास्ति। अत्र संज्ञा भवति त इत्यस्य तवत् इत्यस्य, प्रयोगे तस्य दर्शनं भवति त इति रूपेण तवत् इति रूपेण। अतः अत्र संज्ञा अत्र साधुत्वात् अन्याख्यानात् कान्यस्य च संभवः प्रकृते तथा नास्ति। अतः भिन्नतया तादृशं व्याख्यानं भाष्यकारेण तथैव च कैयटेन विहितं वर्तते। अतः अत्र कश्चन अन्यः परिहारः आश्रयणीयः। भाष्यकारः कथयति भवतु न। एवं तर्हि भावनी संज्ञा विज्ञास्यते। भावनी संज्ञा अर्थात भविष्ये भविष्यत् काले या संज्ञा तत्र स्वीकृता भविष्यति सा एव संज्ञा अधुना तत्र प्रयोगे प्राप्यते। कथमिति चेत् किम् उदाहरणम्? एवं भूतः प्रयोग क्वचित् दृश्यते न वा इति विषये भाष्यकारः कथयति तद् यथा कश्चित् कञ्चित् तन्तुवायम् आह अस्य सूत्रस्य शाटकं वय। यतोहि पूर्वम् इत्थम् आसीत् यत् जनाः स्वगृहे एव सूत्रस्य तत्र सूत्रस्य निर्माणं विधाय सर्वं सूत्रसमूहमादाय तत् तन्तुवाय गृहे गत्वा कथयन्ति स्म यत् एतस्य सूत्रसमुदायस्य शाटकं
धौतवस्त्रं वा अन्यद्वस्त्रं वा वय एवं रूपेण तेषाम् उक्तिः आसीत्। तथैव अत्र भाष्यकारः तथैव प्रतिपादयति असूत्रशाटकं वय सः यः तन्तुवायः सः पश्यति यदि अयं सूत्रसमुदायः शाटकः एव वर्तते तर्हि एतस्य तत्र वयनस्य आवश्यकता नास्ति। यदि शाटकः न वातव्यः अथवा वातव्यः तर्हि सः शाटकः नास्ति। शाटको वः शाटकः अस्ति वातव्यश्च इति विपरीतकथनं वर्तते। अतः इति विपरीतकथनम् अभिप्रेत्य स विचारयति भावनी खलु अस्य संज्ञा अभिप्रेता। अर्थात एतत् सूत्र शाटकं वय इति कथनस्य तात्पर्यम् एतदेव वर्तते। तत्र उते सति एतत् अयं सूत्र समुदायः शाटक इति रूपं ग्रहीष्यति। तो यत् शाटकम् इति रूपं ग्रहीष्यति तस्य तदा शाटक इति संज्ञा भवति। सा भावनी संज्ञा अधुना सूत्र विषये प्रयुक्ता वर्तते। भावनी खलु संज्ञा अभिप्रेत्या समन्ये वातव्यः यस्मिन् उते शाटक इत्येतद् भवति। एवमेव अत्रापि तप्रत्ययस्य तवतु प्रत्ययस्य भूतकाले विधानं भवति। अनन्तरं विधाने तत्र विहितयोः तत्तवतु इत्यनयोः तत्र निष्ठा इति संज्ञा भवति। अतः भाष्यकारः प्रतिपादयति एवं यहापि तौ भूतकाले भवतः ययोः अभिनिर्वृत्तयोः निष्ठा इति एषा संज्ञा भविष्यति। तो एवं अत्र निष्ठा संज्ञा विषये इत्थं समाधानं भगवता भाष्यकारेण अत्र अनुनाश्रय दोष निवारणाय अत्र विचारः कृतः वर्तते। अग्रे तावत् विचारः भवति भवतु नाम एवं भूतः अत्र विचारः आयाति किन्तु तावत् तत्र विचारः प्रवर्तते यत् आदिकर्मणि अपि तत्र निष्ठा प्रत्ययस्य विधानं भवति। आदिकर्मणि विषये यदा निष्ठा इति प्रत्ययस्य विधानं भवति तदा तत्र कथं तस्य निष्ठा इति संज्ञा स्यात् तस्य किंच स्वरूपमिति तावद् विषये अत्रापि तथा विचारः भवति। तत्र भाष्यकारः वार्तिकम् अत्र उपस्थापयति यत् आदिकर्मणि निष्ठा इति। आदिकर्मणि निष्ठा इत्यत्र विषये आदिकर्मणि निष्ठा वक्तव्या प्रकृतः कटं देवदत्तः। अयं तत्र निष्ठा प्रत्ययः अर्थात् त प्रत्ययः आदिकर्मणि यक्तः कर्तरि च इति सूत्रेण भवति। आदिकर्मणि च यः तः स कर्तरि भवति कर्तरि। अतएव अत्र देवदत्तः कटं प्रकृतः इति प्रयोगः अत्र दर्श्यते। तो अयम् उक्तः प्रत्ययः आदिकर्मणि त कर्तरि च इति सूत्रेण विहितः सः भूतकाले न भवति। अतः भूतकाले तस्य अविद्यमानत्वात् अत्र एतस्य निष्ठा संज्ञा भवति वा न वा भवति इति विषये चिन्तनमस्ति। अत्र कैयटः कथयति तत्र आदिकर्म इति शब्दस्य पूर्वं तत्र कः अर्थः इति विचारणीयः। आदिकर्म इति विषये तत्र तावत् कः अर्थः इति विषये अत्र भाष्यकारः पूर्वं वदेत् ततः पूर्वं बालमनोरमकारः तत्र कथयति आरभ्यमानकरणक्रिया
आरभ्यमाण करण क्रिया इति तस्य अर्थः दत्तः वर्तते। अत्रैव तत्त्वबोधनिकारः कथयति आद्येषु क्षणेषु भूतेषु सर्वस्याः क्रियायाः भूतत्वाभावात् निष्ठा न प्राप्नोति वचनम् आदिकर्मयुक्तस्य कर्तव्यविधानार्थं चेत्यः। आदेषु क्षणेषु भूतेषु अर्थात काचन क्रिया भवति पुनः क्रिया यह परिसमाप्तिर जायते समाप्त्यनन्तरं यह आद्य क्षणः तो आदेषु क्षणेषु भूतेषु सर्वस्याः क्रियायाः भूतत्वाभावात् तत्र भूतत्वं न तिष्ठति तर्हि तत्र निष्ठा न प्राप्नोति यतो भूतत्वं नास्ति तर्हि अत्र कथं भवेत् अतः आदिकर्मणि तस्य कर्तव्यविधानं भवति इति तात्पर्यम् आयाति। अत्रैव एतस्य तात्पर्यं तथैव नागेश कैयटोऽपि कथयति आदेषु क्रियाक्षणेषु भूतेषु सर्वस्याः क्रियायाः भूतत्वाभावात् निष्ठा न प्राप्नोति इति वचनं न च आदिकर्मणि तः कर्तरि च इत्येतर्थादेशनम् आदिकर्मनिष्ठायाः ज्ञापकम् इति चेदुच्यते तदा उच्यते इतः क इत्यादिना वर्तमानकालविषयस्य तस्य सम्भवात् तस्यैव एतदर्थादेशनं स्यात् इति तत्र समाहितवान्। अत्र नागेश भट्टोऽपि एतस्य विषये सम्यक् स्वकीयं व्याख्यानं विदधाति। सः कथयति आदिकर्म इति शब्दे यः कर्म शब्दः सः कर्म संज्ञायाः वाचकः नास्ति अपितु क्रियायाः वाचकः वर्तते। कर्म शब्दः क्रियावाची एक फलोद्देश्य प्रवृत्त समूह रूपा चा क्रिया सा क्रिया कीदृशी वर्तते एक फलोद्देश्य प्रवृत्त समूह रूपा चा सा क्रिया वर्तते। अतएव अत्र आद्येषु तत्र वार्तिकस्य फल आदेषु क्रियाक्षणेषु इति विषये तत्र वार्तिकविषये वार्तिकस्य तत्र व्यवहारविषये अत्र वर्तते। सम्पूर्ण समूहस्य व्यपवृत्तत्वे हि भूतव्यवहारः यदा सम्पूर्ण समूहः व्यपवृत्तः भवति तदै भूतव्यवहारः वर्तते अत्र तथा नास्ति। आद्येषु क्रियाक्षणेषु विषये अत्र क्षणशब्दः कीदृशः वर्तते अद्य क्रियाक्षणेषु इत्यत्र सूक्ष्म कालावच्छिन्नः अत्र सः वर्तते। क्षण शब्दः सूक्ष्म ग्राह्य कालोपलक्षणम् सूक्ष्म ग्राह्य कालोपलक्षणं वर्तते। अन्यथा क्षण रूपत्वे क्रियायास्तद्वदेव सूक्ष्म कालावच्छिन्नत्वात् प्रत्यक्षत्वानापत्या क्योंकि यतो हि क्षणस्य तथा प्रत्यक्षं तथा भूतो न भवति क्षणाविच्छिन्नत्वात् क्रियायाः तादृश तद्रूप्यैव अत्र प्रत्यक्षता न स्यात् तर्हि किं स्यात् पश्यमृगो धावति इत्यादेः लोपापत्ति स्यात् अर्थात् पश्यमृगो धावति इति प्रयोगः एव न भवितुमर्हति। एतस्मिन् विषये नागेशभट्टः व्याख्याति वस्तुतः क्रिया अप्रत्यक्षैव वर्तते। यदि अत्र भाष्यकारः तत्र कथयति क्रियाणाम् अत्यन्ता अपरिदृष्टा क्रियाणाम् अत्यन्ता अपरदृष्टा फलानुमेया या क्रिया भवति क्रियया यत् फलं सिद्ध्यति तेन फलेन ज्ञायते तत्र एवं भूता क्रिया अत्र जाता है। तो क्रिया अप्रत्यक्षैव फलानुमेया च वर्तते। अतः भाष्यकारः कथयति तो अवयव रूपेण समुदाय रूपेण च अप्रत्यक्षा इत्यर्थः। अवयव रूपेण समुदाय रूपेण च अप्रत्यक्षा इत्यर्थः। एतस्य पश्यमृगो धावति इत्यत्र यः प्रयोगः वर्तते तत्फल संयोग दर्शनाभिप्रायेण तथा वर्तते। अत्र दृश्य धातु विषये ज्ञान सामान्य लक्षण अत्र वर्तते। एतस्य विचारः अग्रे भविष्यति। तो एवं अत्र आदिकर्मणि यः प्रत्ययः विहितः सः भूतकाले नास्ति तर्हि तस्य निष्ठा इति संज्ञा कथं भविष्यति इति विषये प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति। उच्यते
यद्वा भवन्त्यर्थे यद्वा भवन्त्या अर्थे भाष्यते, भवन्ति या क्रिया तया अर्थे भाष्यते। प्रकृतः कटम देवदत्ता प्रकरोति कटम देवदत्ता इति तथा भवति प्रयोगः। यस्मात् लटर्थः विकल्पेन भाष्यते तत्र सर्वथा न भाष्यते इति कृत्वा निष्ठा तावद् वक्तव्या, अत्र निष्ठा संज्ञा तत्र वक्तुं शक्यते इति तात्पर्यम्। एतस्मिन् विषये भाष्यकारः वार्तिकं प्रस्तूय व्याख्याति न्यायात्वेषा भूतकालता, एषा भूतकालता न्याय्या वर्तते। कुतः? आद्यपवर्गात्, आद्यपवर्गात्, आद्यवर्गात् इत्यस्य किं तात्पर्यम्? अधिः अत्र अपवृक्तः एषं च नाम न्यायः भूतकालः यत्र किंचित् अपवृक्तं दृश्यते। अधिः अत्र अपवृक्तः, अत्र अद धातोः प्रयोगः यः वर्तते स अत्र अपवृक्तः वर्तते। आदिः अत्र अपवृक्तः, एष च नाम न्यायः भूतकालः। अतः अत्र आदिः शब्दः अत्र अपवृक्तः वर्तते, एष च न्यायः भूतकालः, अर्थात् भूतकालता सिद्ध्यति यत्र किंचित् अपवृक्तं दृश्यते। यत्र किंचित् अपवृक्तं दृश्यते तत्र भूतकालता सिद्ध्यति। अत्र कैयटः कथयति आदिभूतः आदिभूते एव अवयव समूह रूपस्य समाप्तत्वात् अस्ति भूतत्वोपपत्तिरित्यर्थः। आदिभूते अवयवे समूह रूपस्य तस्य समाप्तत्वात् अत्र भूतत्वोपपत्तिः भवितुमर्हति। एतस्मिन् विषये कैयटः भर्तृहरेः कारिकां प्रस्तौति। समूहः स तथा भूता प्रतिभेदं समूहेषु समाप्यते ततो भेदे कालभेदस्य संभवः। अर्थात तथा प्रतिभेदं समूहेषु तथा भूतः सः समूहः समाप्यते ततः अभेद कालभेदस्य अभेदे सः संभवः भवितुमर्हति। एवं आदिभूतेऽपि क्षणे कथंचित् तत्र भूतत्वम् आयाति। आदि क्षणे आदि कर्मणि विहिता यः प्रत्ययः तस्यापि निष्ठा इति संज्ञा भवितुमर्हति, न कश्चन दोषः। अग्रे तत्र वार्तिककारः वार्तिकं प्रस्तौति वाचाद्यतन्यां भाष्यते। प्रकृतः वाच अद्यतन्यां भाष्यते, अर्थात क्रियाम् आद्यतन्यां भाष्यते। अत्र वा इति शब्दः वाचाद्यतन्याम्। अत्र अग्रे तत्र उच्यते यदुक्तं यद्वा भवन्त्यर्थे भाष्यते इति तस्य विचारः। लुंगोपि विषये निष्ठाया अयं प्रयोगः। लुंगः अपि विषये अर्थात सामान्य भूत विषयेपि निष्ठायाः अयं प्रयोगः दृश्यते। तस्मात् अवश्यम् आद्यपवर्गात् भूतता एष्टव्या इति अत्र साधितम्। अन्यथा लुगः प्रयोगः न स्यात्, अन्यथा लुगः प्रयोगोऽपि भवितुमर्हति। अग्रे तत्र पुनः अपि आक्षेपः भवति किं शक्यन्ते एते शब्दाः प्रयोक्तुम् इत्यतः न्याय्या एषा भूतकालता। एते शब्दाः किं प्रयोक्तुं शक्यन्ते, एतेषां प्रयोगः भवितुमर्हति। अतः न्याय्या एषा भूतकालता, भूतकालता या स्वीकृता वर्तते स न्याय्या, तत्र दोषः नास्ति इत्यर्थः। अग्रे तावत् तत्र
भाष्यकारः समादधाति नावश्यम प्रयोगादेव अत्र प्रयोगादेव तत्र एव नास्ति यत् प्रयोगादेव तत्र भूतकालता सिद्ध्येत यतोहि तत्र क्रियायाः स्वरूपं कीदृशं वर्तते क्रिया नाम इयम् अत्यन्ता अपरदृष्टा अनुमानगम्या न शक्या पिण्डीभूता निर्दर्शितुम् एतस्य ज्ञानम् अनुमानेन भवति फलं दृष्ट्वा इयं क्रिया तत्र अनुमिता भवति अनुमीयते यदा कश्चन ग्रामं गच्छति सः तत्र कियता कालेन ग्रामं प्राप्नोति तदा अन्यस्मात् ग्रामात् यत् स्वग्रामं प्राप्तवान् तेन ग्रामे स्वकीयाम् उपस्थितिं दृष्ट्वा अनुमुनेति यत् मया काचन क्रिया विहिता येन एतत् ग्राम प्राप्ति संजाता तत्र यत् ग्राम प्राप्ति रूपं फलं तेन सा गमन क्रिया अनुमिता भवति अतएव अत्र प्रयोगः विहितः वर्तते किं शक्यते एते शब्दः प्रयोक्तुम् इत्यतः न्याया एषा भूतकालता नावश्यं प्रयादे क्रिया नाम अत्यंता परिदृष्टा अनुमानगम्या न शक्या पिण्डीभूतं निर्देशितं यथा गर्भो निर्लुठितः इत्यत्रापि तथैव प्रयोगः भवति स असौ येन येन शब्देन अभिसंबध्यते तावति तावति परिसमाप्यते तो सा असौ येन येन शब्देन अभिसंबध्यते सा क्रिया येन येन संबध्यते तावति तावति तस्मिन् तस्मिन् स्थल विशेषे परिसमाप्यते तद यथा कश्चित् पाटलिपुत्रं जिग्मुषुः एकम अगर्हत्वात् इदमद्य गतम् तत्र जिग्मुषुः एकम अहर्गत्वा आह इदमद्य गतम् एकम अह गत्वा तत्र एकदिनं यात्रां कृत्वा इदमद्य गतम् इति न च तावता तस्य ब्रजक्रिया समाप्ता भवति एकदिनं गतं यात्रायां तेन तस्य ब्रजक्रिया समाप्ता न भवति किन्तु यत्तु गतं तद असमीक्ष एतत् प्रयुज्यते इदमद्य गतम् यत्तु गतं तद असमीक्ष एतत् ब्रवीति इदमद्य गतम् एवं विहाप्य यत् कृतं तदभि समीक्ष एतत् प्रयुज्यते प्रकृतः कटः देवदत्तः इति यदि हि वेणिकान्तः कटोभि समीक्षतो भवति तदा प्रकरोति कटम् इत्येव तदा प्रयोगः भवितव्यम् एवं रूपेण सम्यक्तया तस्य व्याख्यानम् अत्र भगवता भाष्यकारेण विहितम् एतत् विषये कैयटः किञ्चित् पुनः वदति अत्यन्ता परिदृष्टा क्रिया नाम इयम् अत्यन्ता अपरदृष्टा अनुमानगम्या न शक्या पिण्डीभूता निर्दर्शयितुम् एतत् विषये तत्र वदति अत्यन्ता परदृष्टा परम प्रधानं प्रमाणं प्रत्यक्षम् अनुमानस्य तत् पूर्वकत्वात् प्रत्यक्ष पूर्वकत्वात् तेन क्रिया न दृश्यते अवयव समूहस्य युगपत् अनुत्पादादनवस्थानाच्च अतः कारिकां प्रस्तौति क्रमात् सदसतां तेषाम् आत्मनः न समूहिनां तद्वस्तु विषयर्यान्ति संबंधं चक्षुरादिभिः क्रमात् सत् असतां तेषां न आत्मनः सद्वस्तु विषयैः तो चक्षुरादिभिः संबंधं सद्वस्तु विषयैः चक्षुरादिभिः संबंधं यान्ति तो क्रमात् सत् असतां तेषां क्रमशः सदात् आश्रयः समूहिनां तत्र
समूह संबध्यते येन तत्र शब्देन प्रत्यायमान येन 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 अवयवेन संबध्यते समूह रूपा सा क्रिया तस्मिटः कानजवा अच्च क्वसुश्च इति सूत्रद्वयम् अत्र दत्तं वर्तते। अनयोः पूर्वं काशिका ग्रन्थे विचारः भवति। काशिका ग्रन्थे अनयोः सूत्रयोः कः अर्थः, अनन्तरं तत्र एतस्य विषये अत्र ज्ञानं करणीयं स्यात्। तत्र अत्र उच्यते प्रयोग तत्र लिटः कानजवा छन्दसि लिटः कानजादेशो वा भवति। छन्दसि लिटः स्थाने कानज भवति। तत्र यथा अग्निं चिक्यानः अत्र चि इति धातुः कि इति धातुः वर्तते। तत्र अत्र लिट् प्रत्ययः वर्तते लिटः स्थाने अत्र कानच भवति। लिट्वद् भावात् तत्र अस्थानवद् भावात् तत्र लिट्त्वमादाय अत्र द्वितीयाधिकारी कृते सति चिक्यानः इति रूपं स्वीक्रियते। एवमेव सोम पवमानः सुषुवाणः इत्यपि रूपं वर्तते। वर्णं सुषुवाणम् एवम् उच्यते। न च तर्हि अहं सूर्यम् उभयतः ददर्श अहं द्यावा पृथिवी आततान। अनयोः तत्र विचारः कथं स्यात्, अत्र कार्यं कथं सम्पद्येत तद्विषये अत्र न च भवति अहं सूर्यम् उभयतः ददर्श अहं द्यावा पृथिवी आततान इति कथं स्यात्, तत्र भूतकालत्वात्। एवं लिंगग्रहणं किं न पूर्वस्य प्रकृतस्य आदेश विधाने विभक्ति विवरणो भविष्यति। लिण् मात्रस्य यथा स्यात् योऽपि परोक्षे विहिता तस्य अयम् आदेशः भवति। तात्पर्यं किमस्ति, न पूर्वस्य प्रकृतस्य आदेश विधाने विभक्ति परिणामो भवति। केवलं पूर्वस्यैव प्रकृतस्य आदेश विधाने विभक्ति विपरिणामो भवति एवं न, अपितु लिड् मात्रस्य यथा स्यात् विपरिणामः। यो परोक्षे विहिता तस्यापि अयम् आदेशः स्यात् तत्रापि तस्य तथा विधानं भूतकाले स्यात्। एवं क्वसुश्च छन्दस् लिटः क्वसुरादेशः भवति। जक्षिवान् पपिवान् अत्रापि तथैव वर्तते। तो एवं रीत्या अत्र विचारः एतस्य सूत्रस्य अत्र वर्तते। छन्दसि लटः क्वसुरादेशः स्यात् क्वशित्यादेशः भवति। जक्षिवान् पपिवान् न च भवति अहं सूर्यम् उभयतः ददर्श। अतः अत्र योग विभागः करणीयः कुत्रचित् भवति कुत्रचित् न वा भवति इति विषये इत्थम् अत्र विचारः सञ्जातः। एतस्य सूत्रस्य विषये भाष्यकारः किं कथयति तावत् वदामः। यत् किमर्थं कानच् क्वसोर् वा वचनम्, अत्र वैकल्पिक विधानं कथं वर्तते। लिटः कानच् वा इति क्वसुश्च इत्यत्र वा इत्यनुवर्तते। कानच् क्वसोर् वा वचनं छन्दसि तिङः दर्शनात्। छन्दसि तिङः प्रयोगोऽपि दृश्यते इति कृत्वा अत्र कानच् प्रत्ययस्य क्वशु प्रत्ययस्य विधान विषये अत्र वैकल्पिक प्रवृत्ति अत्र दर्शिता। कानच् क्वसोर् वा वचनं क्रियते छन्दसि तिङः दर्शनात्। छन्दस् विषयेपि तिङन्त प्रयोगोऽपि भवति। छन्दस् तिङपि दृश्यते यथा अहं सूर्यम् उभयतो ददर्श अहं द्यावा पृथिवी आततान। अत्र तिङः विधानम् अत्र ददर्श इत्यस्य आततान इत्यस्य भूतकाल विषये विधानं वर्तते। अत्रोच्यते नवानेन विहितस्य आदेशवशात्। नवा एतस्य प्रयोजनं वर्तते। एतस्य वा ग्रहणस्य प्रयोजनं नास्ति। किं कारणम्, अनेन विहितस्य आदेशवचनात्। अनेन आदेश विहितस्य आदेशवचनात् विहितस्य सह आदेशः भवति। एवम् अत्र विचारितवान् भाष्यकारः। तत्र एवमस्ति
यत नवा अनेन विहितस्य आदेशो नवा एतत् प्रयोजनं किं कारणम् अनेन विहितस्य आदेशवचनात् अनेन विहितः तत्र आदेशत्वं तस्य स्यात् अस्तु अनेन विहितस्य आदेशः भवति केन इदानीं छन्दसि विहितस्य तो एवं एतस्य विषये तत्र भाष्यकारः कथयति न वा एतत् प्रयोजनमस्ति किं कारणम् अनेन विहितस्य आदेशवचनात् अनेन विहितस्य आदेशवचनं भवति अस्तु अनेन विहितस्य आदेशः केन इदानीं छन्दसि विहितस्य लिटः तिङः श्रवणं भविष्यति केन अत्र इदानीम् एतस्मिन् समये छन्दसि विहितस्य लिटः छन्दः विषये विहितस्य लिटः तिङः श्रवणं भविष्यति इति कथं भवति उच्यते यत् छन्दसि लुङ् लटः ग्रहणम् एवं अस्तु विहितस्य आदेशः केन इदानीं छन्दसि विहितस्य लटः तिङः श्रवणं भवति छन्दसि लुङ् लङ् लिटः इत्यनेन विहितः लिङः लुगस्य श्रवणं भवति तदेतत् वा वचनं तिष्ठतु तावत् सान्यासिकम् एतत् कथनं वर्तते अथ कित्करणं किमर्थं क्वशुश्च इत्यत्र कानच्च इत्यत्र कित्करणं किमर्थं वर्तते संयोगालिट् कित् इत्यनेनैव तत्र तस्य स्वरूपस्य विचारः भवितुमर्हति अग्रे तत्र एतस्मिन् सूत्र विचारः वर्तते अथ कित्करणं किमर्थं कानजो इत्यत्र यः ककारः एवमेव क्वशुश्च इत्यत्र यः ककारः वर्तते अनुबन्धः ककार अनुबन्धः तस्य किं प्रयोजनं वर्तते न असंयोगात् कित् इत्येतत् सिद्ध इत्येव सिद्धम् असंयोगात् कित् इत्येव तत्र सिद्धं स्यात् अस्य प्रयोजनं भाष्यकारः प्रतिपादयति वार्तिकेन च कित्करणं संयोगान्तार्थम् कित्करणम् अत्र वर्तते कित्करणं किमर्थं कित्करणं संयोगान्तार्थं संयोगान्ताः प्रयोजयन्ति संयोगान्ताः ये कार्य विशेषाः ते सिद्धन्तूनाम् इति कृत्वा संयोगान्ताः प्रयोजन्ति इत्युक्तं भगवता भाष्यकारेण वन्धे वृत्रस्य यद् वृधानस्य रोदसी त्वमर्णवान् तद्बधानाम् अरम्णाः अंजेः अजीवान् इति एवं अत्र प्रयोगः अत्र दत्तः वर्तते वन्दे वृत्रस्य यद्बधानस्य अत्र बधानस्य इति जातं वर्तते अत्र संयोगान् तत्र संयोगस्य लोपः एवमेव द्वितीये प्रयोगेपि तथैव वर्तते यदा अत्र त्वम् अर्णवान् वा वृधानान् आरभ्णाः अत्र अर्णवान् इति प्रयोगः वर्तते एवमेव एतेषां प्रयोगाणां स्थितिर्भवति अनया रीत्या तेषां तथा अर्थविशेषे ध्यानात् छान्दसौ कानच क्वसु अर्थात कानच प्रत्ययः क्वसु प्रत्ययः केवलं छन्दसि एव भवति अन्यत्र न भवति इत्यर्थः अग्रे तावत् उच्यते छान्दसौ कानच क्वसु कानच प्रत्ययः क्वसु प्रत्ययः एतौ प्रत्ययौ अपि छान्दसौ अर्थात छन्दसि एव अनयोः विधानं भवति लोके न भवति लिट् च छन्दसि सार्वधातुकमपि भवति लिट् प्रत्ययः अत्र लिट् लकारः यद्यपि अर्धातुकः भवति तथापि आवश्यक कार्य विषये सः तत्र सार्वधातुकम् भवति तत्र सार्वधातुकम् अपित् गित् भवति तो सार्वधातुकम् अपित् तदपि गित् भवति गित्वा दुपधा लोपो भविष्यति एवं अस्य विचारः सम्यक् सम्पन्नः अत्र किं जातम् यत् लिट् च छन्दस् सार्वधातुकं भवति तत्र सार्वधातुकम् अपित्
गिद् भवति ङित्वात् उपधा लोपः भविष्यति इति तत्र समाहितम्। उच्यते अत्र ऋकारान्त गुण प्रतिषेधार्थं वा ऋकारान्तानां गुण प्रतिषेधं तर्हि कित्वं वक्तव्यम् येन अत्र गुणः न स्यात्। ऋकारान्ताः ये शब्दाः सन्ति अयं च लिट् ऋकारान्तानां प्रतिषेध विषये गुणः आरभ्यते स यथैवैह प्रतिषेधं वादित्वा गुणो भवति तेरतु तेरु इत्यादि सरसु एवं इहापि तीराणः इत्यादि रूपेण अत्र गुणः वर्तन्ते। तो एवं अत्र कथयति आचार्यः सम्प्रति एवं इहापि तितीर्वान् तितीराणः इत्यादौ कर्तव्यवान् भवति पुनः अत्र कित्करणात् प्रतिषिध्यते तिच्करणं न विद्यते एवं अत्र उच्यते। अतएव अत्र कथितम् अस्ति पुनः कित्करणात् प्रतिषिद्धे तस्मात् कित्वं कर्तव्यम् लिटः एवं अत्र एतस्मिन् विषये उच्यते यत् पुनः कित्करणात् प्रतिषिद्धते तस्मात् कित्वं कर्तव्यम् लिटः कानज्वा इति एवं रूपेण एतस्य विचारः सञ्जातः। अग्रे यतोहि अधिकः विचारः वर्तते कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।